नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। कोळिकोड वयनाड मण्डलयोः सशीघ्रं परस्परं सम्बन्धितुं विभावनं कृतायाः आनक्काम्पोइल मेप्पाडी तुरङ्गमार्गस्य निर्माणार्थं शिलाघातमिति प्रधानकर्मणः उद्घाटनम् आनक्काम्पोइल भाग्ये मुख्यमंत्री श्री पिणराई विजयन महोदयः निरवहत्। अपघात साध्यताः सन्ति इत्यतः कर्शन नियन्त्रणाः एव उद्घाटनप्रदेशे स्थापिताः आसन्। माध्यमप्रवर्तकाः जनप्रतिनिधयः उद्योगस्थाः अभिभाव्य शतसङ्ख्येभ्यः एव उद्घाटनदेशे प्रवेष्टुम् अनुमतिम् अदात्। इतरेभ्यः दर्शनार्थम् आनक्काम्पोइल विद्यालये सौकर्याणि अदुश्च। 8.37 किलोमीटर दैर्घ्ययुक्तस्य अस्याः रथ्यायाः आविर्भावात् परं द्वयोः मण्डलयोः गमनागमन पर्यटनमेखलासु महान्ति परिवर्तनानि भवेयुः इति तज्ञाः वदन्ति। अतीतदिने CPM संघ अङ्गत्वम् उपेक्षमाणं श्री जी सुधाकरन महोदयं सान्त्वयितुं तीव्रयत्नानि एव CPM संघः करोति। CPM केन्द्रसङ्घाङ्गं श्रीमती CS सुजाता श्री जी सुधाकर महोदयम् अस्य गृहमागत्य भाषणं कृतवती। गतदिने आलप्पुझ जिल्लायां पेरुम्बलम सेतोः उद्घाटने तं मुख्यातिथिम् अकरोत् च। मुख्यमंत्री श्री पिणराई विजय महोदयः एव अस्य सेतोः उद्घाटनं निरवहत्। एतदर्थं सार्वजनीन प्रवृत्ति विभाग मन्त्री श्री मोहम्मद रियाज महाशयमिमम् उद्घाटने आमन्त्रितवान् च। भूतपूर्व मन्त्रिणं तम् आलप्पुझ मण्डले सर्वत्र समारोहेषु अवगणय्य एव CPM संघः वर्तते इत्येव अस्य प्रधान परिभवः। धन्यवादः।